ओम नमो नारायणाय। अथ श्रीमद् भगवद् गीता माहात्म्यम्। शास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णो पदमाप्नोते भयशोकादिवर्जितः। गीता अध्ययनशीलस्य प्राणायामपरस्य च नैव सन्तेः पापानि पूर्वजन्म कृतानि च। मल निर्मोचनं पुंसां जलस्नानं दिने दिने सकृत् गीताम्बसे स्नानं संसारमलनाशनम्। गीता सुगीता कर्तव्या किमन्ये शास्त्र विस्तरै या स्वयं पद्मनाभस्य मुखपद्माद्विनिस्रिता। भारतामृत सर्वस्वं विष्णुर्वक्ता द्विनिःसृतं गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं महत्। एकं शास्त्रं देवके पुत्र गीतं एको देवो देवके पुत्र एव एको मंत्रस्तस्य नामानि यानि कर्माप्यकं तस्य देवस्य सेवा कर्माप्यकं तस्य देवस्य सेवा।